ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। यदि गन्धवत्वं पृथिव्याः लक्षणमुच्यते तर्हि उत्पन्नविनष्टघटे आद्यक्षणावच्छिन्ने घटे च अव्याप्तिः। इत्यतः तत्र लक्षणान्तरम् उक्तं किमिति समानासत्ताभिन्नजातम्। तर्हि गुणानाधिकरणा सत्ताभिन्ना च या जातिः तादृशजातम् इत्यर्थः। तर्हि सत्ताभिन्नत्वस्य अनुपादाने किं भवति? गुणसमानाधिकरणजातिमत्वम् इति भवति। तर्हि समानाधिकरणा जातिः कीदृशी जातिर्भवेत्? गुणसमानाधिकरणा जातिः इत्युक्तौ का भवेत्? सत्ता अपि भवति, सत्ता द्रव्यकर्म विद्यते इत्यतः गुणाधिकरणत्वमुपजाय गुणकर्मणोः अतिव्याप्तिः अर्थाभिन्नत्वम् इति निवेशितम्। तर्हि इदानीं सत्ताभिन्नत्वनिवेशने का जातिः स्वीकार्या अत्र? गुणसमानाधिकरणा या सत्ताभिन्ना जातिः नाम? महोदय ध्वनिः सम्यक् न आयाति। गुणसमानाधिकरणा सत्ताभिन्ना जातिः इत्युक्तौ का जातिः भवेत्? द्रव्यत्वजातिः। द्रव्यत्वजातिः एवं अन्याः अपि जातयः। यतः साक्षात् व्याप्तिः इति नोक्तं खलु। सत्ताभिन्नाः याः काश्चन जातयः नाम काकाः भवन्ति गुणसमानाधिकरणाः पृथिवीत्वजातिः अपि भवितुमर्हति। एवं रूपेण तर्हि गुणसमानाधिकरणसत्ताभिन्नजातिः द्रव्यत्वादिजातिः तादृशजातिमत्वम् उत्पत्तिक्षणावच्छिन्ने घटेप्यस्ति, आद्यक्षणावच्छेदेन घटेप्यस्ति, एवमेव उत्पन्नविनष्टघटेप्यस्ति। यतः जातिः तावत् नित्या, अतः तस्याः उत्पत्तिः न भवति इत्यतः उत्पत्तिक्षणप्रभृति। किमर्थं पूर्वं गुणादिग्रहणे क्लेशः इत्युक्तौ गुणादीनाम् अनित्यत्वम्। अतः अनित्यत्वात् तेषां कारणत्वं द्रव्यस्य उपपादनीयम् इत्युक्तौ उत्पत्तिक्षणे तेषां द्रव्याणां कारणत्वम् उपपादयितुं तत्र गुणस्य उत्पत्तिः न सम्भवति इत्युक्तम्। किन्तु जातिः तावत् नित्या, नित्यमेकम् अनेकानुगतं सामान्यम् इति उच्यते, नित्यम् इत्युच्यते। तर्हि तस्य उत्पत्तिरपि नास्ति नाशोऽपि नास्ति। अतः उत्पत्तिप्रभृतिद्रव्येण घटादिना सह द्रव्यत्वादिजातिः भवति इत्यतः पृथ्वीत्वजातिर्वा गुणसमानाधिकरणसत्ताभिन्नजातिमत्वम् इदं द्रव्यस्य सामान्यस्य लक्षणम् इति वक्तुं शक्नुमः। द्रव्यसामान्यलक्षणम् इति चेत् पृथ्वीत्वजातिः न भवति, द्रव्यत्वजातिरेव भवति। यदि इदानीं पृथिव्याः लक्षणम् इति चेत् पृथिवीत्वम् इत्यपि स्वीकर्तुं शक्यते। अतः प्रकृते तु द्रव्यसामान्यलक्षणं खलु उच्यते, अतः गुणसमानाधिकरण। यदि पृथिव्याः लक्षणं वक्तव्यं चेत् गन्धसमानाधिकरण इति वक्तुं शक्यते। तर्हि पुनः आशंका, ननु एवमपि एकं रूपं रसात् पृथक् इति व्यवहारात् रूपादौ अतिव्याप्तिरिति चेत् एकं रूपं रसात् पृथक्, रसात् रूपं पृथक् वा न वा? पृथक् एव। एकं रूपम् इति सम्भवति वा न वा? प्रतीतिः सम्भवति। एकं रूपं रूपद्वयम् इत्येवं रूपेण। तर्हि तत्र एकत्वं गुणः। एकम् इत्यस्य अर्थः कः? एकत्वसङ्ख्याविशिष्टम् इत्यर्थः। एकः घटः इत्युक्तौ एकत्वसङ्ख्याविशिष्टः घटः इत्यर्थः। तर्हि एकशब्दस्य एकत्वसङ्ख्याविशिष्टः इत्यर्थः। तर्हि एकं रूपम् इति यदा उच्यते तर्हि किमस्ति? एकत्वसङ्ख्याविशिष्टम्। किम् एकत्वसङ्ख्याविशिष्टं रूपं? नाम एकत्वसङ्ख्याविशिष्ट अभिन्नं रूपम् इति एकं रूपम् इत्यस्मात् बोधः भवति। तर्हि इदानीम् एकत्वसङ्ख्या कुत्र अस्ति इति उच्यते? न ज्ञायते अनया प्रतीत्या रूपे।
तर्हि इदानीं गुणः एकत्वरूपः गुणः कुत्र अस्ति? रूपे अस्ति। तत्र द्रव्यत्वजाति किं सत्ता भिन्ना जातिः गुणत्वजातिः, सत्ता भिन्ना जातिः गुणत्वजातिरपि। तर्हि गुणे रूपे एकत्वरूपसंख्याप्यस्ति, सत्ता भिन्न गुणत्वजातिरप्यस्ति इत्यतः गुणसमानाधिकरणसत्ताभिन्नजातिमत्वम् इति लक्षणस्य रूपे अतिव्याप्तिः। रूपः रूपं गुणः प्रकृते द्रव्यसामान्यलक्षणमुच्यते, अतः अलक्ष्ये लक्षणसत्त्वात् अतिव्याप्तिः। अवगतम्? शङ्का अवगता वा न वा? आमाम् अवगतम्। न अमृतायाः मुखे किमपि अस्ति? महोदय तद् नावगतं महोदय। एकं रूपम् इत्यत्र रूपं गुणः वा न वा? रूपं गुणः। एकं रूपमित्यनेन एकत्वसंख्या रूपे अस्ति इति ज्ञायते वा न वा? आं महोदय। तर्हि लक्षणं किमुक्तं द्रव्यसामान्यस्य? गुणसमानाधिकरणसत्ताभिन्नजातिमत्वं खलु उक्तं। तर्हि गुणः इत्यनेन एकत्वसंख्या स्वीक्रियते गुणशब्देन। गुणसमानाधिकरणत्वं कुत्र, सामानाधिकरण्यं कुत्र उच्यते? सत्ताभिन्नजातौ। तर्हि एकत्वनिष्ठ आधेयता निरूपित अधिकरणता रूपे, रूपनिष्ठ अधिकरणता निरूपित आधेयताश्रयः या सत्ताभिन्ना जातिः गुणत्वजातिः, तादृशजातिमत्वं गुणे अस्ति इति कृत्वा रूपलक्षणस्य गुणे अतिव्याप्तिः, रूपादौ अतिव्याप्तिः। गुणत्वजातिमत्वं गुणे अस्ति इत्यतः, अथवा रूपत्वजातिश्चेत् रूपं रूपेव अस्ति इत्यतः तत्र द्रव्यलक्षणस्य गुणे अतिव्याप्तिः इत्यागतं। रूपादिगुणे अतिव्याप्तिः इति चेत् ननु एवमपि एकं रूपं रसात् पृथको इति व्यवहारात् रूपादौ अतिव्याप्तिरिति चेन्न एकार्थसमवायादेव तादृशव्यवहारोपपत्तौ गुणे गुणानङ्गीकारात्। अयमेकम् एकः सिद्धान्तः। गुणे गुणानङ्गीकारात्। गुणे गुणः न भवति, द्रव्ये एव गुणः भवति, न तु गुणे। अतः एकं रूपम् इत्यत्र एकत्वरूप गुणः रूपात्मके गुणे भवति इति वक्तुं न शक्यते। किन्तु कथं तर्हि एकं रूपम् इति प्रतीतिः? एकं रूपम् इति प्रतीतिस्तु अस्ति खलु, तत् कथम् उपपाद्यते इति चेत् एकार्थसमवायात्। एकार्थसमवायः, एकार्थसमवायः इत्यस्य अभिप्रायः कः? समवायसम्बन्धावच्छिन्न समवायसम्बन्धगणितसामानाधिकरण्यं। नाम यस्मिन् द्रव्ये रूपमप्यस्ति एकत्वसंख्याप्यस्ति। किं? यस्मिन् द्रव्ये रूपमप्यस्ति एकत्वसंख्याप्यस्ति, तर्हि तद्द्रव्य अन्तर्भावेन, नाम तद्द्रव्यमाधारीकृत्य रूपस्य एकत्वस्य च सामानाधिकरण्यं सम्भवति। कथं सामानाधिकरण्यं? समवायसम्बन्धघटितसामानाधिकरण्यं। नाम एकत्वनिष्ठ समवायसम्बन्धावच्छिन्नाधेयता निरूपित अधिकरणतावत् यत्किञ्चित् द्रव्यं, तादृशद्रव्यनिष्ठ अधिकरणता निरूपित समवायसम्बन्धावच्छिन्नाधेयत्वं रूपे इति इदम् एकार्थसमवायः इत्यर्थः। एकार्थसमवायात् इत्यस्य। तर्हि एकं रूपम् इत्यत्र वस्तुगत्या एकत्वरूपसंख्यायाः समवायसम्बन्धेन आश्रयः रूपम् इति न अर्थः। समवायसम्बन्धघटितसामानाधिकरण्यसम्बन्धेन एकत्वसंख्याविशिष्टं रूपम् इत्यर्थः। नाम एकम् इत्यस्य एकत्वसंख्याविशिष्टम् इत्यर्थः। केन सम्बन्धेन एकत्वसंख्याविशिष्टं? न तु समवायसम्बन्धेन एकत्वसंख्याविशिष्टम्, अपि तु सामानाधिकरण्यसम्बन्धेन इत्यर्थः। तर्हि सामानाधिकरण्यसम्बन्धेन इति यदा उच्यते, एकत्वरूपगुणस्य स्वनिष्ठ, नाम एकत्वरूपगुणस्य स्वनिष्ठ आधेयता निरूपित अधिकरणता सम्बन्धेन रूपे अन्वयः न सम्भवति। नाम पूर्वम् अतिव्याप्तिः कथमुक्ता? गुण समानाधिकरण इत्यत्र गुणः नाम एकत्वं, तन्निष्ठाधेयता निरूपिताधिकरणता रूपे इति स्वीकृत्य खलु अतिव्याप्तिरुक्ता। इदानीं तस्य अभिप्रायः कः? एकत्वनिष्ठ समवायसम्बन्धावच्छिन्नाधेयता निरूपिताधिकरणत्वं रूपे इति स्वीकृत्य अतिव्याप्तिरुक्ता।
किन्तु इदानीं गुणस्य नाम एकत्वस्य रूपस्य च न तु समवायसम्बन्धावच्छिन्नाधेयता निरूपित अधिकरणत्वम् इति सम्बन्धः अपि तु समवायसम्बन्धावच्छिन्नाधेयता निरूपित अधिकरणतावन्निष्ठाधिकरणता निरूपित समवायसम्बन्धावच्छिन्नाधेयत्वम् इत्यर्थः इति सम्बन्धः नाम सामानाधिकरण्यसम्बन्धः तयोर्मध्ये अस्ति न तु आधार आधेयभावरूप सम्बन्धः इत्यतः पूर्वोक्त प्रतीतिमादाय नाम एकं रूपं रसात् पृथको इति प्रतीतिमादाय गुणसमानाधिकरणसत्ता भिन्नजातिमत्वरूपं लक्षणं द्रव्यलक्षणं रूपादिगुणे अस्ति इति अतिव्याप्तिकथनं न संगच्छते एकार्थ समवायादेव तादृश व्यवहारोपपत्तौ नाम तादृश व्यवहार उपपादन संभवे उपपत्तौ नाम उपपादन संभवे गुणे गुणानंगीक किमर्थम् एवं रीत्या कल्पनीयं गुणे गुणानंगीकारात् गुणे एकस्मिन् गुणे अन्यः गुणः साक्षात् संबंधेन न भवति नाम समवायादि संबंधेन समवाय संबंधेन विशिष्य न भवति यथा द्रव्ये गुणः समवाय संबंधेन भवति तद्वत् गुणे गुणः समवाय संबंधेन न भवति इति सिद्धान्तः अतः प्रकृते गुणसमानाधिकरणसत्ता भिन्नजातिमत्वम् इति द्रव्यसामान्यलक्षणम् उपपद्यते तत्र न कोऽपि क्लेशः अस्ति इति उक्तम् अनन्तरं रूपरसगन्धस्पर्शसंख्यापरिमाणपृथक्त्व संयोगविभागपरत्वापरत्व गुरुत्वद्रवत्व स्नेहशब्दबुद्धिसुखदुःखेच्छाद्वेषप्रयत्न धर्माधर्मसंस्काराश्चतुर्विंशतिर्गुणाः गुणान् विभजते रूपेति द्रव्य तर्हि इदानीं द्रव्यसामान्यलक्षणम् उक्तं तद्वत् गुणसामान्यलक्षणम् उच्यते द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः किं द्रव्यकर्म भिन्नत्वे सति सामान्यवत्वं सामान्यं नाम किं जातिः सा सत्ता जातिर्वा अन्या जातिर्वा इति नास्ति यदि केवलं सामान्यवत्वं सामान्यं नाम जातिः जातिमत्वम् इति उच्यते जातिः कुत्र अस्ति द्रव्यगुणकर्मसु त्रिष्वप्यस्ति जातिः अतः जातिमत्वम् इत्युक्तौ द्रव्यगुण इदानीं गुणलक्षणं खलु अतः द्रव्यकर्मणोः अतिव्याप्तिः अतः द्रव्यकर्म भिन्नत्वम् इति उक्तं गुणत्वजातिमान् वा नाम द्रव्यकर्म भिन्नत्वे सति सामान्यवान् सामान्यवत्वम् इति वा गुणसामान्यलक्षणं गुणत्वजातिमान् वा गुणत्वजातिमत्वं वा लघुत्वं मृदुत्व कठिनत्वादीनां विद्यमानत्वात् कथं चतुर्विंशतिगुणा इति चेत् अत्रापि पुनः आशंका चतुर्विंशतिर्गुणाः इत्युक्तं किन्तु एतदपेक्षया अतिरिक्तं लघुत्वं मृदुत्वं कठिनत्वम् एतेपि अनुभूयन्ते वा न वा लघुत्वं गुरुत्वमस्ति किन्तु लघुत्वमपि अस्ति खलु तस्य प्रतिद्वन्द्वी लघुत्वमपि गुणः एव नाम लैट् वेट् इति उच्यते अनन्तरं मृदुत्वं साफ्ट् कठिनत्वं हार्ड् इत्यादिकं सर्वमपि अस्माभिर्ज्ञायते एव तर्हि एते गुणाः अनुभूयन्ते किन्तु ते तु गुणाः एव खलु नाम द्रव्ये एव खलु ज्ञायते लघुत्वं वा कठिनत्वं वा इदं तर्हि कथं चतुर्विंशतिगुणाः एव तदतिरिक्ताः अपि गुणाः सन्ति खलु इति आशंकायाम् उच्यते न लघुत्वस्य गुरुत्वाभावरूपत्वात् मृदुत्वकठिनत्वयोः अवयवसंयोगविशेषरूपत्वात् लघुत्वं नाम किं गुरुत्वाभावः यथा तमः नाम तेजोभावः तद्वत् लघुत्वं नाम गुरुत्वाभावः अभावः अतः अभावस्तु पदार्थः एव अतः क्लेशः नास्ति तर्हि मृदुत्वकठिनत्वं नाम किम् इदं किमुच्यते अवयवसंयोगविशेषः इदं यदि स्मर्यते मालिक्यूल् स्ट्रक्चर् इत्युच्यते खलु साधारणतया किं ब्रिक् संस्थाप्य सालिड् ब्रिक् क्रियते चेत् तत्र मालिक्यूल् स्ट्रक्चर् तद् बहु किं बहु टैट् भवति गैस् मध्ये किञ्चित् एवं रूपेण लिक्विड् मध्ये भिन्नरूपतया तादृशम् अत्र उच्यते नाम तेषां यत्किञ्चित् भवतु कुत्र गुरुत्वमस्ति नाम कुत्र कठिनत्वमस्ति इत्युक्तौ यत्र अवयवानां संयोगः अत्यन्तं कनिष्ठः नाम अत्यन्तं कनिष्ठः इति न अत्यन्तं दृढः अस्ति नाम इदानीं यत्किञ्चित् स्वीक्रियताम् इदानीं कार्क् बाल् ज्ञायते वा कार्क् बाल् ज्ञायते वा न ज्ञायते वेदांशी न ज्ञायते पश्यति क्रिकेट् नैव पश्यति एवं पश्यामि तर्हि तैः यद् उपयुज्य क्रीड्यते तद् भवति कार्क् बाल् इति उच्यते रब्बर् बाल् ज्ञायते बौन्सिङ्ग् बाल् ज्ञायते
इदानीम् इतोपि तदपेक्षया बालानां क्रीडार्थम् इतोपि मृदु भवति। तर्हि तत्र किमस्ति, कठिनात् मृदुपर्यन्तं बहु विभिन्नकन्दुकाः भवन्ति। तत्र तेषु कः भेदः अस्ति इत्युक्तौ तेषाम् अवयवानां संयोगः क्वचित् अत्यन्तं घनिष्ठः, क्वचित् अत्यन्तं सरलः, एवं खलु। यत्र फ्लफीनेस् अपेक्षते तत्र किञ्चित् लूस् भवेत्, तदेव बहु टैट् क्रियते चेत् तदेव कठिनं भवति। तर्हि तदेव उच्यते प्रकृते अवयवसंयोगविशेषरूपत्वात् इति तदेव उच्यते। अतः अवयवसंयोगविशेषः, संयोगः कः गुणः उक्तः 24 गुणेष्वेव अस्ति सः। अतः मृदुत्वं कठिनत्वम् इति पुनः गुणान्तरत्वेन नाम अतिरिक्तगुणत्वेन तस्य परिगणनं नापेक्षते। यथा वा लघुत्वं गुरुत्वाभावः इति अभावे अन्तर्भावः, एवं मृदुत्वं कठिनत्वम् अवयवसंयोगविशेषः इति तत्र संयोगे एव तस्यापि अन्तर्भावः इत्यभिप्रायः। तदनन्तरम् उत्क्षेपणापक्षेपण आकुञ्चन प्रसारण गमनानि पंचकर्माणि कर्म विभजयेत् उत्क्षेपणेति संयोग भिन्नत्वे सति संयोग असमवायि कारणं कर्मत्वजातिमद्वा। तर्हि इदानीं कर्म सामान्य लक्षणं किं, संयोग भिन्नत्वे सति संयोग असमवायि कारणत्वं किं, संयोग भिन्नत्वे सति संयोग असमवायि कारणत्वं। पूर्वमुक्तं खलु, संयोगः कतिविधः, द्विविधः, कर्मजन्यः संयोगजन्यश्च। तर्हि संयोगे असमवायि कारणं किं भवेत्, भवति चेत् कर्म भवति, अन्यथा संयोगो वा भवति। नाम यत्र संयोगः जायते तत्र तस्मिन् द्रव्ये प्राक् क्रिया भवति चेदेव तत्र संयोगः भवति, एवं खलु। हस्तदण्डसंयोगः अस्ति, तर्हि हस्ते क्रियातः हस्तदण्डसंयोगः जायते, तर्हि हस्तदण्डसंयोगः हस्तेऽप्यस्ति दण्डेऽप्यस्ति, तर्हि संयोगः यत्र हस्ते तत्रैव क्रियापि अस्ति। तर्हि यथा वा कपालद्वयसंयोगात् घटः उत्पद्यते, घटं प्रति च कपालद्वयसंयोगः समवायिकारणम्, एवमेव यत्र वा संयोगः उत्पद्यते तत्रैव कर्माप्यस्ति इत्यतः तत्र पुनः असमवायिकारणत्वम्। इदानीम् अत्र असमवायिकारणलक्षणं किमिति प्रष्टुमर्हामि वा? असमवायिकारणलक्षणम् उक्तं वा न वा? उक्तं। तत् स्मर्यते वा न्यायबोधन्यां विद्यमानम्? कार्येण कारणेन वा सह एकस्मिन् अर्थे समवेतं सत्कारणम् असमवायिकारणम्। तस्य निष्कृष्टं किमपि लक्षणं न्यायबोधन्याम् उक्तम्? न स्मर्यते। सः अग्रिमपाठे तत् स्मृत्वा वदतु। अनन्तरं तर्हि इदानीं संयोगभिन्नत्वं किमर्थम् इति चेत् संयोगजसंयोगः अप्यस्ति इत्युक्तं। हस्तपुस्तकसंयोगात् कायपुस्तकसंयोगः, तत्र यत्र संयोगेन संयोगः उत्पद्यते तत्र द्वितीयसंयोगं प्रति नाम संयोगजसंयोगं प्रति संयोगः एव असमवायिकारणं भवति। अतः संयोग असमवायिकारणत्वम् इत्येतावन्मात्रमुच्यते चेत् संयोगे अतिव्याप्तिः, अतः संयोगभिन्नत्वम् इति लक्षणे दलम्। अथवा कर्मत्वजातिमद्वा कर्मत्वजातिमत्वं वा। अत्र सर्वत्रापि द्रव्यसामान्यलक्षणं, गुणसामान्यलक्षणं, कर्मसामान्यलक्षणम् इत्यादिकम् उक्तम्, इदं स्मर्तव्यम्। तर्हि पुनः अत्रापि आशङ्का, ननु भ्रमणादेरप्यतिरिक्तस्य कर्मणः सत्त्वात् पञ्चेत्यनुपपन्नम् इति चेत् न भ्रमणादीनामपि गमनेऽन्तर्भावात् न पञ्चत्वविरोधः। तर्हि अत्र पूर्वं यथा वा मृदुत्वं कठिनत्वम् इत्यादिकम् उक्तं, तद्वत् प्रकृते भ्रमणं रेचनं स्यन्दनोर्ध्वज्वलनमेव च इति उच्यते कारिकावल्यां। भ्रमणं रेचनं नाम निस्सारः, पैप्तः यदि जलं बहिरागच्छति खलु तद् तादृशं। स्यन्दनं नाम किं, फ्लोयिंग, फ्लो। ऊर्ध्वज्वलनम्, अग्निः ऊर्ध्वं ज्वलति। तर्हि इदं सर्वमपि क्रियाविशेषः एव खलु। तर्हि उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनम् इत्यपेक्षया अन्यत् सर्वमपि अस्ति खलु अतिरिक्तमपि कर्म इति चेत् अन्यत् सर्वं भ्रमणादीनामपि गमने अन्तर्भावात् यद्यद् अतिरिक्तम् एतद् अतिरिक्तं कर्म यद्यदस्ति तत् सर्वमपि गमने एव अन्तर्भवति इति उच्यते।
अतः पञ्चत्वविरोधो नास्ति। एवं रीत्या कुतः वक्तव्यं पञ्चत्वमित्येव किमर्थम् इति चेत् इदं सर्वं सूत्र आधारितं भवति, न वैशेषिकसूत्राणि वा अथवा न्यायसूत्राणि वा आश्रित्यैव इदं शास्त्रं प्रवर्तते। अतः शास्त्रे अस्माकं सम्प्रदायः कथं भवति इत्युक्तौ यथाशक्ति यत् मूलभूतं सूत्रं वा अथवा मूलभूतं यत् स्रोतः भवति तस्य तिरस्कारः नैव क्रियते। यतः तत् तैः तपसा तत् सर्वं दृष्टं, न तैः अस्माभिरिव किञ्चित् विचार्य लिखितम् इति न भवति। सम्प्रदाये कथम् अङ्गीक्रियते इत्युक्तौ तेषामपि ऋषित्वम् अङ्गीक्रियते, तर्हि मुनित्वं वा नाम तेषामपि यथा वा वेदे उपलभ्यमानवेदस्य अर्थवर्णनं कथं कर्तव्यम् इत्येव चिन्त्यते, न कदापि अयं मन्त्रः सम्यक् न भाति अतः त्यजामः इति कदापि न भवति। वेदे यः मन्त्रः दृश्यते नाम उपलभ्यमानः अस्ति तस्य अर्थवर्णनं कथं वा स्यात् इति चिन्त्यते। तस्य अर्थवर्णनं कथं वा कर्तव्यम् इति विचारः। अत एव सर्वमपि वाक्यशास्त्रं नाम पूर्वमीमांसाशास्त्रं सर्वमपि तत्रैव यत्नं करोति। न्यायशास्त्रमपि तदानुकूल्यं यद्यत् अपेक्षितं तत्सर्वमेव विचारयति। अतः विद्यमानस्य वेदस्य कथं वा अर्थवर्णनं कर्तव्यम् इत्येव शास्त्रस्य यथा तद्वत् नाम किमर्थं तत्सर्वं ऋषिदृष्टं, मन्त्रद्रष्टारः खलु ऋषयः, तद्वदेव इमानि सूत्राण्यपि न्यायसूत्राणि वा भवन्तु, वैशेषिकसूत्राणि वा, जैमिनिसूत्राणि वा, बादरायणसूत्राणि नाम ब्रह्मसूत्राणि वा भवन्तु, सर्वमपि ऋषिप्रणीतत्वात् ऋषिप्रोक्तत्वात्, प्रणीतत्वं न प्रोक्तं, तर्हि तैः किञ्चित् दृष्ट्वा तथा विलिखितमित्यतः तस्य यथायोग्यम् अस्माभिः अत्र निर्वचनं क्रियते, तस्य परित्यागः नैव क्रियते। अतः तत्र वैशेषिकसूत्रेषु पञ्चैव कर्माणि इति अस्ति इत्यतः पञ्चकर्माणि इत्येव अङ्गीक्रियते। अन्यद् यद्यत् तत्र विप्रतिपत्तिर्वा या काचित् भवति तादृशविप्रतिपत्तेः निरासस्तु यथा कथञ्चित् क्रियते। यथा इदानीम् अतिरिक्तानां कर्मणां गमने अन्तर्भावः इति कथञ्चित् तस्य मार्गः कथं तद् उपपद्यताम् इति विचार्य तथैव तत्र निर्णीयते। अतः तदग्रे व्याख्याने आगच्छति स्वतन्त्रेच्छस्य नियोगपर्यनियोगानर्हस्य ऋषेः सम्मतत्वात् मुनेः सम्मतत्वात् इति उच्यते। अतः तेषां कृते तिरस्कारः नैव क्रियते तेषां वचनानां। भवतु समापयामः। परमपरञ्चेत् द्विविधं सामान्यं विभजते परमिति। सामान्यं नाम जातिः, परमधिकदेशवृत्ति, अपरं न्यूनदेशवृत्ति। सामान्यादिचतुष्टये जातिर्नास्ति। तर्हि जातिः कुत्र? द्रव्यगुणकर्मसु त्रिष्वेव, न तु सामान्यविशेषसमवाय अभावेषु। जातौ अपि जातिर्नास्ति। नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव विशेषं विभजते नित्येति। पृथिव्यादिचतुष्टयस्य परमाणवः आकाशादिपञ्चकं नित्यद्रव्याणि। तर्हि नित्यद्रव्याणि नाम कानि इत्युक्तौ अत्र उक्तं पृथिव्यादिपरमाणुचतुष्टयम् आकाशादिपञ्चकम् एतेषां परस्परभेदसाधनार्थं विशेषः अङ्गीक्रियते इति। इदं न्यायबोधिन्याम् उक्तं किञ्चित् स्मर्तव्यम्। अत्र इदानीम् इदम् आधारीकृत्य तस्य चिन्तनं कर्तव्यम्। अत्र यदस्ति तदेव न, यदि इदमस्ति तर्हि तत् सम्बद्धं तत्र न्यायबोधिन्यां किमस्ति इति कृत्वा तत्र सर्वत्रापि यद्यदस्ति तत्सर्वम् अनेन व्याजेन तस्य चिन्तनं कर्तव्यं। यत्र यत्र समवायकारणत्वम् असमवायकारणत्वम् आगच्छति तत्र सर्वत्र किं लक्षणमुक्तं, तस्य समन्वयः अत्र कथं कर्तुं शक्यते इत्यादिकमपि चिन्तनीयं। तदानीमेव तस्य चिन्तनं भवति, अस्यापि दार्ढ्यता सम्पद्यते। अन्यथा केवलम् अत्र विद्यमानमेव क्रियते चेत् तेन फलं किमपि न भवति। समवायस्त्वेक एव समवायस्य भेदो नास्ति इत्याह समवायस्त्विति। एकः एव समवायः इति उच्यते। समवायद्वयम् इति किमपि नास्ति, सर्वत्र एकः एव समवायः भवति। अभावश्च चतुर्विधः प्रागभावः प्रध्वंसाभावो अत्यन्ताभावो न्योन्याभावश्चेति अभावं विभजते अभाव इति। अत्र किमपि वक्तव्यं तथा नास्ति। तर्हि विश्वेश्वरं साम्बमूर्तिं प्रणतत्य गिरां गुरुं टीकां शिशुहितां कुरुवे तर्कसङ्ग्रहदीपिकाम्।